नमस्ते, मम नाम अदितिः। अहमद्य हिरण्यकताम्रचूडकथां कथयामि। पञ्चतन्त्रस्य मित्रसम्प्राप्तितन्त्रे विद्यमानाम् इमां कथां हिरण्यको नाम मूषकः कथयति। अस्ति दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरं। तस्य नातिदूरे मठायतनं भगवतः श्रीमहादेवस्य। तत्र च ताम्रचूडो नाम परिव्राजकः वसति स्म। स च नगरे भिक्षाटनं कृत्वा प्राणयात्रां समाचरति। भिक्षाशेषं च भिक्षापात्रे निधाय तद्भिक्षापात्रं नागदन्ते अवलम्ब्य पश्चात् रात्रौ स्वपिति। प्रत्यूषे च तदन्नं कर्मकराणां दत्त्वा देवतायतने सम्मार्जनादिकार्याणि समाज्ञापयति। अन्यस्मिन्नहनि मम बान्धवैः निवेदितं। स्वामिन्, मठायतने सिद्धमन्नं मूषकभयात् तत्रैव भिक्षापात्रे निहितं नागदन्ते अवलम्बितं तिष्ठति सदैव। तद्वयं भक्षयितुं न शक्नुमः। स्वामिनः पुनरगम्यं किमपि नास्ति। तत् किं वृथा अटनेन अन्यत्र? अद्य यत्र यथेच्छं भुञ्जामहे भवत्प्रसादात्। तदा कर्ण्य अहं सकलयूथपरिवृतः तत्र गतः। उत्पत्य च तस्मिन् भिक्षापात्रे समारूढः। तत्र भक्ष्यविशेषाणि सेवकानां दत्त्वा पश्चात् स्वयमेव भक्षयामि। एवं नित्यमेव तदन्नं भक्षयामि। परिव्राजकोऽपि यथाशक्ति रक्षति। परं यदा निद्रान्तरितः भवति तदा अहं तत्र आरुह्य आत्मकृत्यं करोमि। अथ कदाचित् तेन मम त्रासार्थं महान् यत्नः कृतः। जर्जरवंशः समानीतः। तेन सुप्तोऽपि मम भयात् भिक्षापात्रं ताडयति। अहमपि अभक्षिते अपि अन्ने प्रहारभयात् अपसर्पामि। एवं तेन सह सकलां रात्रिं विग्रहपरस्य मे कालः व्रजति। अथ अन्यस्मिन्नहनि तस्य मठे बृहत्स्फिक् नामा परिव्राजकः तस्य सुहृत् तीर्थयात्राप्रसङ्गेन समायातः। तं दृष्ट्वा प्रतिपत्तिपूर्वकम् अभ्यागतक्रियया नियोजितवान्। ततश्च रात्रौ एकत्र दर्भशय्यायां द्वावपि प्रसुप्तौ धर्मकथां कथयितुम् आरब्धौ। अथ बृहत्स्फिक्कथागोष्ठीषु स ताम्रचूडः मूषकत्रासार्थं व्याक्षिप्तमनाः जर्जरवंशेन भिक्षापात्रं ताडयन् तस्य शून्यं प्रतिवचनं प्रयच्छति। अथ असौ अभ्यागतः परं कोपमुपागतः। तमुवाच, भोः ताम्रचूड, परिज्ञातः त्वं सम्यक् न सुहृत्। तेन मया सह साह्लादं न जल्पसि। उक्तञ्च नाभ्युत्थानक्रिया यत्र नालापा मधुराक्षराः गुणदोषकथा नैव तत्र हर्म्येन गम्यते। तदेकमठप्राप्त्या अपि त्वं गर्वितः नैतद्वेत्सि यत् त्वया मठाश्रयव्याजेन नरकोपार्जनं कृतम्। उक्तञ्च नरकायमतिस्ते चेत् पौरोहित्यं समाचर वर्षं यावत् किमन्येन मठचिन्तां दिनत्रयम्। तन्मूर्ख, शोचितव्ये अपि अर्थे त्वं गर्वितः। तदहं त्वदीयं मठं रात्रौ अपि परित्यज्य यास्यामि। अथ तत् श्रुत्वा भयत्रस्तमनाः ताम्रचूडः तमुवाच, भो भगवन्, मैवं वद। न त्वत्समः अन्यः मम सुहृत् कश्चिदस्ति। परं तच्छ्रूयतां गोष्ठीशैथिल्यकारणम्। एष दुरात्मा मूषकः प्रोन्नतस्थाने धृतमपि भिक्षापात्रम् उत्प्लुत्य आरोहति। भिक्षाशेषं च भक्षयति। तदाभावात् मठे मार्जनक्रियापि न भवति। तन्मूषकत्रासार्थम् एतेन वंशेन भिक्षापात्रं मुहुर्मुहुः ताडयामि, नान्यत्कारणमिति। अपरम् एतत् कुतूहलं पश्य अस्य दुरात्मनः यत् मार्जारमर्कटादयः अपि तिरस्कृताः अस्य उत्पतनेन। बृहत्स्फिक् आह, अथ ज्ञायते तस्य बिलं कस्मिंश्चित् प्रदेशे।
ताम्रचूड आह भगवन् न वेद्मि सम्यक्। स आह नूनं निधानस्योपरि तस्य बिलं निधानोष्मणा निश्चितं प्रकूर्दते असौ। उक्तञ्च ऊष्मापि वित्तजो वृद्धिं तेजो नयति देहिनां किं पुनस्तस्य सम्भोगस्त्यागकर्मसमन्वितः। तथा च नाकस्माच्छाण्डिलीमातर्विक्रीणाति तिलैस्तिलान् लुञ्चितानितरैर्येन हेतुरत्र भविष्यति। ताम्रचूड आह किमेतत्? बृहत्स्फिक् शाण्डिलीतिलविक्रयकथाम् अब्रवीत्। एकदा अहं कस्मिंश्चित् स्थाने प्रावृट्काले व्रतग्रहणनिमित्तं किञ्चित् ब्राह्मणं वासार्थं प्रार्थितवान्। तेन शुश्रूषितः सुखेन देवार्चनपरः तिष्ठामि। अथान्यस्मिन् अहनि प्रत्यूषे ब्राह्मणब्राह्मणी संवादे दत्तावधानः शृणोमि। तत्र ब्राह्मण आह ब्राह्मणी प्रभाते दक्षिणायनसङ्क्रान्तिः अनन्तदानफलदा भविष्यति। तदहं प्रतिग्रहार्थं ग्रामान्तरं यास्यामि। त्वया एकस्य ब्राह्मणस्य भगवतः सूर्यस्य उद्देशेन किञ्चित् भोजनं दातव्यम्। तत् श्रुत्वा ब्राह्मणी पुरुषतरवचनैः तं भर्त्सयमाना प्राह, कुतस्ते दारिद्र्योपहतस्य भोजनप्राप्तिः? तत्किं न लज्जसे एवं ब्रुवाणः? अपि च न मया तव हस्तलग्नया क्वचिदपि लब्धं सुखम्। न मिष्टान्नस्य आस्वादनं न च हस्तपादकण्ठादिभूषणम्। तच्छ्रुत्वा भयत्रस्तोऽपि विप्रः मन्दं मन्दं प्राह, ब्राह्मणी नैतद्युज्यते वक्तुम्। उक्तञ्च ग्रासादपि तदर्धञ्च कस्मान्नो दीयतेऽर्थिषु इच्छानुरूपो विभवः कदा कस्य भविष्यति। ईश्वराः भूरिदानेन यल्लभन्ते फलं किल दरिद्रस्तच्च काकिन्या प्राप्नुयादिति नः श्रुतम्। एवं ज्ञात्वा दारिद्र्याभिभूतैः अपि स्वल्पात् स्वल्पतरं काले पात्रे च देयम्। उक्तञ्च सत्पात्रं महती श्रद्धा देशः कालो यथोचितं यद्दीयते विवेकज्ञैस्तदनन्ताय कल्पते। तथा च अतितृष्णा न कर्तव्या तृष्णां नैव परित्यजेत् अतितृष्णाभिभूतस्य शिखा भवति मस्तके। ब्राह्मणी आह कथमेतत्? ब्राह्मणः पुलिन्दशूकरशृगालकथां कथयति। अस्ति कस्मिंश्चित् वनोद्देशे कश्चित् पुलिन्दः। एकदा तेन वने अञ्जनपर्वतशिखराकारः शूकरः समासादितः। अथासौ तेन तीक्ष्णसायकेन समाहतः। अथ कोपाविष्टचेतसा शूकरेण दंष्ट्राग्रेण पाटितोदरः पुलिन्दः गतासुर्भूतले न्यपतत्। अथ पुलिन्दं व्यापाद्य शूकरोऽपि शरप्रहारवेदनया पञ्चत्वं गतः। एतस्मिन्नन्तरे कश्चित् आसन्नमृत्युः निराहारतया पीडितः शृगालः इतस्ततः परिभ्रमन् तं प्रदेशम् आजगाम। यावत् वराहपुलिन्दौ द्वावपि पश्यति तावत् प्रहृष्टः व्यचिन्तयत्, भोः सानुकूलो मे विधिः, तेनैव एतत् अचिन्तितं भोजनम् उपस्थितम्, अथवा साध्विदमुच्यते। अकृतेऽप्युद्यमे पुंसामन्यजन्मकृतं फलं शुभाशुभं समभ्येति विधिना सन्नियोजितम्। तदहं तथा भक्षयामि यथा बहून्यहनि मे प्राणयात्रा भवति। प्रथमं धनुष्कोटिगतं स्नायुपाशं भक्षयामि। उक्तञ्च शनैः शनैश्च भोक्तव्यं स्वयं वित्तमुपार्जितं रसायनमिव प्राज्ञैः हेलया न कदाचन। इत्येवं निश्चित्य
सः चापचटितां कोटिं मुखमध्ये प्रक्षिप्य स्नायुं भक्षितुं प्रवृत्तः। ततश्च त्रुटिते पाशे चापकोटिः तुलादेशं विदार्य मस्तकमध्येन शिखा इव निष्क्रान्ता। सोऽपि तद्वेदनया मृतः। ब्राह्मण आह अतोऽहं ब्रवीमि अतितृष्णा न कर्तव्या इति। ब्राह्मणी न श्रुतं भवत्या। आयुः कर्म च वित्तं च विद्या निधनमेव च पञ्चैतानि हि सृज्यन्ते गर्भस्थस्यैव देहिनः। अथैवं सा तेन प्रबोधिता ब्राह्मणी आह यद्येवं तदस्ति मे गृहे स्तोकः तिलराशिः। ततस्तिलान् लुञ्चित्वा तिलचूर्णेन ब्राह्मणं भोजयिष्यामि। तद्वचनं श्रुत्वा ब्राह्मणः ग्रामं गतः। सापि तिलान् उष्णोदकेन सम्मर्द्य लुञ्चित्वा सूर्यतापे दत्तवती। अत्रान्तरे तस्याः गृहकर्मव्यग्रायाः तिलानां मध्ये कश्चित् सारमेयः मूत्रोत्सर्गं चकार। तं दृष्ट्वा सा चिन्तितवती। अहो नैपुण्यं पश्य पराङ्मुखीभूतस्य विधेः यदेते तिलाः अभोज्याः कृताः। तदहम् एतान् समादाय कस्यचित् गृहं गत्वा लुञ्चितैः अलुञ्चितान् आनयामि। सर्वोऽपि जनः अनेन विधिना प्रदास्यति। अथ यस्मिन् गृहे अहं भिक्षार्थं प्रविष्टः तत्र गृहे सापि तिलानादाय विक्रयं कर्तुं प्रविष्टा। आह च गृह्णातु कश्चित् अलुञ्चितैः लुञ्चितान् तिलान्। अथ तद्गृहगृहिणी प्रहृष्टा यावत् अलुञ्चितैः लुञ्चितान् गृह्णाति तावत् अस्याः पुत्रेण कामन्दकीयशास्त्रं दृष्ट्वा व्याहृतम्। मातः अग्राह्याः खल्विमे तिलाः नास्याः अलुञ्चितैः लुञ्चिताः ग्राह्याः। कारणं किञ्चित् भविष्यति येन एषा अलुञ्चितैः लुञ्चितान् प्रयच्छति। तच्छ्रुत्वा तया परित्यक्ताः ते तिलाः। बृहत्स्फिक् आह अतोऽहं ब्रवीमि नाकस्माच्छाण्डिली मातः इति। अथ ज्ञायते तस्य क्रमणमार्गः। ताम्रचूड आह भगवन् ज्ञायते यतः एकाकी न समागच्छति किन्तु असङ्ख्ययूथपरिवृतः सर्वजनेन सह आगच्छति याति च। अभ्यागत आह अस्ति किञ्चित् खनित्रकं। स आह बाढम् अस्ति। एषा सर्वलोहमयी सुहस्तिका गृह्यताम्। अभ्यागत आह तर्हि प्रत्यूषे त्वया मया सह स्थातव्यं येन द्वावपि तत्पादानुसारेण गच्छावः। मयापि तद्वचनम् आकर्ण्य चिन्तितम्। अहो विनष्टोऽस्मि। नूनमनेन यथा निधानं ज्ञातं तथा दुर्गमपि अस्माकं ज्ञास्यति। उक्तं च सकृदपि दृष्ट्वा पुरुषं विबुधा जानन्ति सारतां तस्य हस्ततुलयापि निपुणाः फलप्रमाणं विजानन्ति। ततोऽहं भयत्रस्तमनाः सपरिवारः दुर्गमार्गं परित्यज्य अन्यमार्गेण गन्तुं प्रवृत्तः। ततः यावत् अग्रतः गच्छामि तावत् बृहत्कायः मार्जारः समायाति। स च मूषकवृन्दम् अवलोक्य तन्मध्ये सहसा उत्पपात। अथ ते मूषकाः मां कुमार्गगामिनम् अवलोक्य गर्हयन्तः हतशेषाः रुधिरप्लावितवसुन्धराः तमेव दुर्गं प्रविष्टाः। अथ अहमेकः अन्यत्र गतः। शेषाः मूढतया तत्रैव दुर्गे प्रविष्टाः। अत्रान्तरे स दुष्टपरिव्राजकः रुधिरबिन्दुचर्चितां भूमिम् अवलोक्य तेनैव मार्गेण दुर्गम् उपागतः। ततश्च सुहस्तिकया खनितुम् आरब्धः। अथ तेन खनतां प्राप्तं तन्निधानं यस्योपरि सदैव अहं कृतवसतिः यस्योष्मणा महादुर्गमपि गच्छामि। ततः हृष्टमनाः ताम्रचूडम् इदमूचे अभ्यागतः।
भोः भगवन् इदानीं स्वपिः निःशङ्कः अस्योष्मणा मूषकः ते जागरणं सम्पादयति। एवमुक्त्वा तन्निधानमादाय मठाभिमुखं प्रस्थितौ द्वावपि। अहमपि यावत् निधानरहितं स्थानम् आगच्छामि तावत् अरमणीयम् उद्वेगकारकं तत् स्थानं वीक्षितुमपि न शक्नोमि। अचिन्तयं च किं करोमि, क्व गच्छामि, कथं मे स्यात् मनसः प्रशान्तिः। एवं चिन्तयतः मे महाकष्टेन सः दिवसः व्यतिक्रान्तः। अथ अस्तमिते अर्के सोद्वेगः निरुत्साहः तस्मिन् मठे सपरिवारः प्रविष्टः। अथ अस्मत्परिग्रहशब्दम् आकर्ण्य ताम्रचूडः भूयोऽपि भिक्षापात्रं जर्जरवंशेन ताडयितुं प्रवृत्तः। अथ अभ्यागतः आह, सखे मा भैषीः, वित्तेन सह गतः अस्य कूर्दनोत्साहः। सर्वेषामपि जन्तूनाम् इयमेव स्थितिः। उक्तञ्च यदुत्साही सदामर्त्यः परा भवति यज्जनान् यदुद्धतं वदेद्वाक्यं तत्सर्वं वित्तजं बलम्। अथाहं तत् श्रुत्वा कोपाविष्टः भिक्षापात्रम् उद्दिश्य विशेषात् उत्कूर्दितः अप्राप्तः एव भूमौ निपतितः। तत् श्रुत्वा असौ मे शत्रुः विहस्य ताम्रचूडम् उवाच, भोः पश्य कौतूहलम्। अर्थेन बलवान् सर्वोऽप्यर्थयुक्तश्च पण्डितः पश्यैनं मूषकं व्यर्थं स्वजातेः समतां गतम्। तत्स्वपिः त्वं गतशङ्कः यदस्य उत्पतनकारणं तदावयोः हस्तगतं जातम्। अथवा साध्विदमुच्यते, दंष्ट्राविरहितः सर्पो मदहीनो यथा गजः तथार्थेन विहीनोऽत्र पुरुषो नामधारकः। तच्छ्रुत्वा अहं मनसा विचिन्तितवान्, अहो सत्यमाह ममैष शत्रुः, यतः मम अङ्गुलिमात्रमपि कूर्दनशक्तिः नास्ति। तद्धिगर्थहीनस्य पुरुषस्य जीवनम्। उक्तञ्च सन्तोऽपि न हि राजन्ते दरिद्रस्येतरे गुणाः आदित्य इव भूतानां श्रीर्गुणानां प्रकाशिनी। शुष्कस्य कीटघातस्य वह्निदग्धस्य सर्वतः तरोरप्यूषरस्थस्य वरं जन्म न चार्थिनः। एवं विलप्य भग्नोत्साहः तन्निधानं गण्डोपधानीकृतं दृष्ट्वा व्यर्थश्रमः स्वं दुर्गं प्रभाते गतः। ततश्च मद्भृत्याः मिथः जल्पन्ति, अहो असमर्थः अयम् उदरपूरणे अस्माकं केवलमस्य पृष्ठलग्नानां बिडालादिभ्यः विपत्तयः। तत्किमनेन आधारितेन यत्सकाशान्न लाभः स्यात् केवलास्युर्विपत्तयः सस्वामी दूरतस्त्याज्यो विशेषादनुजीविभिः। एवं तेषां वचांसि मार्गे शृण्वन् स्वदुर्गं प्रविष्टः अहम्। यावत् निर्धनत्वात् परिजनमध्यात् कश्चिदपि मम न सम्मुखे अभ्येति तावन्मया चिन्तितम्। अहो धिगियं दरिद्रता। एवं मे चिन्तयतः ते भृत्याः मम शत्रूणां सेवकाः जाताः। ते च माम् एकाकिनं दृष्ट्वा विडम्बनां कुर्वन्ति। अथ मया भूयः चिन्तितं, यत्तस्य कुतपस्विनः समाश्रयं गत्वा वित्तपेटां शनैः शनैः विदार्य तस्य निद्रावशङ्गतस्य स्वदुर्गे तद्वित्तम् आनयामि, येन भूयोऽपि मे वित्तप्रभावेण आधिपत्यं भविष्यति। उक्तञ्च लज्जन्ते बान्धवास्तेन सम्बन्धं गूहयन्ति च मित्राण्यमित्रतां यान्ति यस्य न स्युः कपर्दकाः। अधनो दातु कामोऽपि सम्प्राप्तो धनिनां गृहं मन्यते याचकोऽयं धिग्दारिद्र्यं खलु देहिनाम्। अतः वित्तापहारं विदधतः यदि मे मृत्युः स्यात् तथापि शोभनम्। उक्तञ्च स्ववित्तहरणं दृष्ट्वा यो हि रक्षत्यसून्नरः पितरोऽपि न गृह्णन्ति तद्दत्तं सलिलाञ्जलिम्।
एवं निश्चित्य रात्रौ तत्र गत्वा निद्रावशम् उपागतस्य पेटायां यावन्मया छिद्रं कृतं तावत् प्रबुद्धः दुष्टतापसः। ततश्च जर्जरवंशप्रहारेण शिरसि ताडितः कथञ्चित् आयुष्येषतया निर्गतोऽहं न मृतश्च। धन्यवादः।